सदा बालरूपापि विघ्नाद्रिगन्त्री महादन्ति वक्त्रापि पञ्चास्यमान्या विधीन्द्राधिमृग्या गणेशाभिधामे विदत्तां श्रियं कापि कल्याणमूर्तिः। न जानामि शब्दं न जानामि चार्थं न जानामि पद्यं न जानामि गद्यं चिदेका षडास्या हृदि द्योतते मे मुखान् निस्सरन्ते गिरश्चापि चित्रं मयूराधिरूढं महावाक्यगूढं मनोहारिदेहं महच्चित्तगेहं महीदेवदेवं महावेदभावं महादेवभागं भजे लोकपालं यदा सन्निधानं गता मानवामे भवाम्भोधिपारं गतास्ते तदैव इति व्यञ्जयन् सिन्धुतीरे यास्ते तमीरे पवित्रं पराशक्तिपुत्रं यथाब्देस्तरङ्गाः लयं यान्ति तुङ्गाः तथैव पदस्सन्निधौ सेवतां मे इति वोर्मिपङ्क्तिगीर्णां दर्शयन्तं सदा भावये हृत्सरोजे गुहन्तं गिरौ मन्निवासे नरायेऽधिरूढाः तदा पर्वते राजते धिरूढाः इतीव ब्रुवन् गन्धशैलाधिरूढः सदेवो मुदे मे सदा षण्मुखोऽस्तु महाम्बोधितीरे महापापचोरे मुनीन्द्रानुकूले सुगन्धाख्यशैले गुहायां वसन्तं सभासारसन्तं जनार्तिं हरन्तं श्रयामो गुहन्तं रसस्वर्णगेहे नृणां कामदोहे सुमस्तोमसञ्चन्नमाणिक्यमञ्चे समुद्यत्सहस्रार्कतुल्यप्रकाशं सदा भावये कार्तिकेयं सुरेशं रणध्वंसके मञ्जुळे अत्यन्तशोणे मनोहारिलावण्यपीयूषपूर्णे मनःषट्पदो मे भवक्लेशतप्तः सदा मोदतां स्कन्दते पादपद्मे सुवर्णावदिव्यं बलिर्भासमानां कोणकिङ्किणी मे कलाशोभमानां रसत्येम पट्टेन विद्योतमानां कटिम्बावये स्कन्दते दीप्यमानां पुलिन्देशकन्या घनाभोगतुङ्गस्तनालिङ्गनासक्तकाश्मीररागं नमस्त्यां जगं तारकाले तवोरस्वभक्तावदे सर्वदा सानुरागं विदोकृत्तदण्डां स्वदीनादण्डानि निरस्ते वशुण्डान् द्विषत्कारदण्डानि हतेन्द्रादिषण्डान् जगत्राणशमुण्डानि सदा ते प्रचण्डान् श्रये बाहुदण्डानि सदा शारदाः षण्मृगाङ्कायदिस्युः समुद्यन्त स्थिताश्चेत् समन्तात् सदा पूर्णबिम्बाः कलङ्कैश्च हीनाः तदा त्वन्मुखानां मृपे स्कन्दसाम्यं स्फुरन्मन्दहासैः सहंसानि चञ्चत्कटाक्षावधि भृङ्गसङ्गोज्ज्वलानि सुदास्यन्ति बिम्बादराणि ईशसूनो तवालोकये षण्मुखाम्बोरुहानि विशालेषु कर्णान्तदीर्घेषु अजस्रं दयास्यन्दिषु द्वादशसु ईक्षणेषु मयीषत्कटाक्षः सकृत्वातितश्चेत् भवेत्ते दयाशीलकानामहानिः सुताङ्गोद्भवो मेसि जीवेति षड्धा जपन्मन्त्रमीशो मुदाजिकृते यान् जगद्बालवृद्भ्यो जगन्नाथतेभ्यः किरीटोज्ज्वलेभ्यो नमो मस्तकेभ्यः स्फुरद्रत्नकेयूरहाराभिरामश्चलत्कुण्डलश्रीलसद्गण्डभागः कटौ पीतवासाः करे चारुशक्तिः पुरस्तात् ममास्तां पुरालेस्तनूजः इगायागि वत्सेति हस्तान् प्रसार्य आह्वयत्यादरात् शङ्करे मातुरङ्गात् समुत्पत्यतातमिश्रयन्तं कुमारं हरासृष्टगात्रं वजे बालमूर्तिं कुमार ईशसूनो गुहा स्कन्दा सेनापते शक्तिमाने मयूराधिरूढा पुलिन्दात्मजाकान्त भक्तार्तिहारिन् प्रभो तारकाले सदा रक्षमां त्वं प्रशान्तेन्द्रिये नष्टसंज्ञे विचेष्टे कपोद्गारिवक्त्रे भयोत्कम्पिगात्रे प्रयाणं मुखे मय्यनाथे तदानीं दुतं मे दयाळो भवाग्रे गुगत्वं कृतान्तस्य दूतेषु चण्डेषु कोपात् दह छिन्दिभिन्दिगिति मां तर्जयत्सु मयूरं समारुह्य माभैरिति त्वं पुरःशक्तिपाणिः ममायागि शीघ्रं प्रणम्यासगत्पादयोस्ते पतित्वा प्रसाद्य प्रभो प्रार्थये अनेकवारं न वक्तुं क्षमोऽहं तदानीं कृपाब्धे न कार्या अन्तकाले मनागप्युपेक्षा सहस्राण्डभुक्ता त्वया शूरनामा हतस्तारकसिंहभक्तश्च दैत्यः ममान्तर्हृदिस्थं अनक्लेशमेकं न हंसि प्रभो किं करोमि क्वयामि अहं सर्वदा दुःखभारावसन्नः भवान् दीनबन्धुः त्वदन्यं न याचे भवद्भक्तिरोधं सदा कृत्तपादं
ममादिं द्रुतं नाशय उमासुतत्वम् अपस्मारकुष्ठक्षयार्षप्रमेघज्वरोन्मादगुरुमादिरोगमहान्तः पिशाचाश्च सर्वे भवत्पत्रभूतिं विलोक्य क्षणात् तारकारे द्रवन्ते दृशिस्कन्दमूर्तिः श्रुतौ स्कन्दकीर्तिः मुखे मे पवित्रं सदा तच्चरित्रं करे तस्य कृत्यं वपुस्तस्य मृत्यं गुहे सन्तु दीनाः ममाशेषभावाः मुनीनामुताहोरणां भक्तिभाजाम् अभीष्टप्रदाः सन्ति सर्वत्र देवाः नृणाम् अन्त्यजानामपि स्वार्थदाने भुवान् देवमन्यं न जाने करत्रं सुताबन्धुवर्गः पशुर्वा नरो वातनादि गृहे ये मदीयाः यजन्तो नमन्तस्तुवन्तो भवन्तं स्मरन्तश्च ते सन्तु सर्वे कुमारा मृगाः पक्षिणो दंशकाये च दुष्टाः तथा व्याधयो बाधकाये मदङ्गे भवच्चक्तितीक्ष्णाग्रभिन्नाः सुदूरे विनश्यन्तु ते चूर्णितक्रौञ्च शैला जनित्री पिता च स्वपुत्रा पराधं सखेते न किं देवसेनाधिनाथा अहञ्चादिबालो भवान् लोकतातः क्षमस्वापराधं समस्तं महेश नमः केकिने शक्तगे चापि तुभ्यं नमश्चागतुभ्यं नमः कुक्कुटाय नमः सिन्धवे सिन्धुदेशाय तुभ्यं पुनः स्कन्दमूर्ते नमस्ते नमोऽस्तु जयानन्दभूमन् जयापारधामन्ने जयामोघकीर्ते जयानन्दमूर्ते जयानन्दसिन्धो जयाशेषबन्धो जयत्वं सदा मुक्तिदानेश सोनो भुजङ्गाख्यवृत्तेन कृत्वं स्तवं यः पठेद्भक्तियुक्तो गुहं सम्प्रणम्य सपुत्रान् करत्रं तरुं दीर्घमायुः लभेत् स्कन्दसायुज्यमन्ते नरस्सः इति श्रीशङ्करभगवतः कृतौ श्रीसुब्रह्मण्यभुजङ्गस्तोत्रं सम्पूर्णम्।